दीक्षायोगमुनक सर्वमङ्गलमुनक श्री अय्यप्पस्वामि अष्टोत्तरशतनामावली लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं हरिहरात्मजं त्वं श्यास्तारं प्रणमाम्यहम् ॐ श्री अय्यप्प अष्टोत्तरशतनामावली ॐ महाशास्ते नमः ॐ शिल्पशास्त्रे नमः ॐ लोकशास्त्रे नमः ॐ महाबलाय नमः ॐ धर्मशास्ते नमः ॐ वीरशास्ते नमः ॐ कालशास्ते नमः ॐ महोजसे नमः ॐ गजाधिपाय नमः ॐ ङ्गपतये नमः ॐ व्याघ्रपतये नमः ॐ महाद्युतये नमः ॐ गणाध्यक्षाय नमः ॐ महागुणगणाय नमः ॐ अग्रगण्याय नमः ॐ नक्षत्राधिपाय नमः ॐ चन्द्ररूपाय नमः ॐ वलाहकाय नमः ं दूर्वाश्यामाय नमः ॐ महारूपाय नमः वों ऋग्वेदरूपाय नमः ॐ क्रूरदृष्टये नमः ॐ मनामयाय नमः ॐ त्रिनेत्राय नमः ॐ कालान्तकाय नमः ॐ नरादिपाय नमः ॐ दक्षयज्ञनाशकाय नमः ॐ कल्हारकुसुमप्रियाय नमः ॐ उत्पलाकाराय नमः ॐ मदनाय नमः ॐ माधवसुताय नमः ॐ मन्दारकुसुमप्रियाय नमः ॐ मदालसाय नमः ॐ वीरशास्त्रे नमः ॐ महासर्पविभूषणाय नमः ॐ महासुराय नमः ॐ महाधीराय नमः ॐ महापापविनाशकाय नमः ॐ असिहस्ताय नमः ॐ शरदराय नमः ॐ हालाहलधरसुताय नमः ॐ अग्निनयनाय नमः ॐ अर्जुनपतये नमः ॐ अनङ्गमदनातुराय नमः वो दुष्टग्रहाधिपाय नमः ॐ स्यास्ते नमः वों शिष्टरक्षणदीक्षिताय नमः ॐ राजराजार्चिताय नमः ॐ राजशेखराय नमः ॐ राजसोत्तमाय नमः ॐ मञ्जुलेशाय नमः ॐ वररुचये नमः ॐ वरदाय नमः ॐ वायुवाहनाय नमः ॐ वज्राङ्गाय नमः ॐ विष्णुपुत्राय नमः ॐ खड्गपानये नमः ॐ बलोद्धताय नमः ॐ त्रिलोकज्ञानाय नमः ॐ अतिबलाय नमः ॐ कस्तूरीतिलकाञ्चिताय नमः ॐ पुष्कराय नमः ॐ पूर्णधवलाय नमः ओं पूर्णवेषाय नमः ॐ कृपालयाय नमः ॐ पाशेहस्ताय नमः ॐ भयापहाय नमः ॐ ओंकाररूपाय नमः ॐ पापज्ञाय नमः ॐ पाषण्डरुधिरासनाय नमः ॐ पञ्चपाण्डवसंरक्षकाय नमः ॐ सर्वपापविनाशकाय नमः वो परपापविनाशकाय नमः ॐ पञ्चवक्त्रकुमाराय नमः वों पञ्चाक्षरपरायणाय नमः वं पण्डिताय नमः ॐ श्रीधरसुताय नमः ओं न्यायाय नमः ॐ कवचिने नमः ॐ कवीनामधिपतये नमः ॐ काण्डयजुषे नमः ॐ तर्पणप्रियाय नमः वं श्यामरूपाय नमः वं नव्यधान्याय नमः वं सत्सन्तापविनाशकाय नमः वं व्याघ्रचर्मदराय नमः ॐ शूलिने नमः ॐ कृपालवे नमः वों वेणुवादनाय नमः वों कम्बुकण्ठाय नमः ओं किरीटादिविभूषिताय नमः ॐ दुज्जटये नमः वों वीर्यनिलयाय नमः वों वीराय नमः वों वीरेन्द्रवन्दिताय नमः वं विश्वरूपाय नमः वों वीरपतये नमः वों विविदार्धफलप्रदाय नमः ॐ महारूपाय नमः वो चतुर्बाहवे नमः वों परपाशविमोचकाय नमः ॐ नागकुण्डलधराय नमः ॐ रत्नकिरीटाय नमः ॐ जटाधराय नमः ॐ नागालङ्कारसंयुक्ताय नमः ॐ नानारत्नविभूषितदेहाय नमः ॐ पूर्णाम्बा नमः ॐ पुष्कलाम्ब नमः ॐ हरिहरपुत्राय नमः